भगवते वासुदेवाय अथ चतुर्थोऽध्यायः। ब्रह्म उवाच इत्युक्त्वा भगवान् विष्णुः पुनरागजनार्दनः वयं गच्छेम पार्श्वस्याः प्रणमन्दः पुनः पुनः सेयं वरा माया महामाया दास्यते वरान् हि नमः स्तुवामः सन्निधिं प्राप्य निर्भया चरणान्तिके यदि नो वारयिष्यन्ति द्वारस्था परिचारकाः फडिष्यामश्च तत्रस्ताः स्तुतिं देव्या समाहिताः इत्युक्ते हरिणा वाक्ये सुप्रहृष्टौ सुसंस्थितौ जादौ प्रमुदितौ कामं निकटे गमनाय च ओमित्युक्त्वा हरिं सर्वे विमानत्वरिदास्त्रयः उत्तीर्य निर्गदा द्वारी शङ्खमाना मनस्यलं द्वारस्थान् वीक्ष्यतान् सर्वान् देवी भगवती तदा स्मितं कृत्वा चकाराशु स्तां स्त्रीं स्त्रीरूपधारिणः वयं युवदयो जाताः सुरूपाश्चारुभूषणाः विस्मयं परमं प्राप्ताः गदास्तत्सन्निधिं पुनः सा दृष्ट्वा न स्थितान् तत्र स्त्रीरूपाचरणान्तिके व्यालोकयदचार्वाङ्गी प्रेम सम्पूर्णयादृशां प्रणम्यतां महादेवीं पुरतः संस्थिता वयं परस्परं लोकयन्तः स्त्रीरूपाचारुभूषणाः पादपीडं प्रेक्षमाणा नानामणिविभूषितं सूर्यकोटिप्रदीकाशं स्थितास्तत्र वयं त्रयः काश्चित् रक्ताम्बरास्तत्र सहचर्यः सहस्रशः काश्चित् नीलाम्बरा नार्य तदा पीताम्बरा शुभाका देव्या सर्वा शुभाकारा विचित्राम्बरभूषणाका विरेजुपार्श्वदस्तस्याः परिचर्या परा किल जगुश्चत्नन्दृदुश्चान्याः पर्युपासन्दता श्रियः वीणामारुदवाद्यानि वादयन्तो मुदान्विदाः शृणु नारद वक्ष्यामि यदृष्टं तत्र चाद्भुतं नगदर्पणमध्ये वै देव्यश्चरणपङ्कजे ब्रह्माण्डमखिलं सर्वं तत्र स्थावरजङ्गमम् अहं विष्णुश्च रुद्रश्च वायुरग्निर्यमो रविः वरुणः शीतगुत्वष्टा कुबेरपाकशासनः पर्वदा सागरन्नद्यो गन्धर्वाप्सरस्तदा विद्यावः श्वेतश्चित्राङ्गदस्तदा नारदा तृम्बरश्चैव हा हा हुस्तदैव च अश्विनौ वसवः साध्यः सिद्धाश्च पितरस्तदा नागाशेयादयः सर्वे किन्नरो रागराक्षसाः वैकुण्ठो ब्रह्मलोकश्च कैलासपर्वतोत्तमः सर्वं तदखिलं दृष्टं नखमध्यस्थितं च तद् मज्जन्मदपङ्कजं तत्र स्थितोकं च दुराननः शेषशायी जगन्नाथ तदा च मधुकैडबहु एवं दृष्टं मया तत्र पादपद्मनखे स्थितं विस्मितोकं तदो वीक्ष्य किमेतद्दिति शङ्कितः विष्णुश्च विस्मयाविष्टः शङ्करश्च तदासितः तां तदा मे निरे देवी वयं विश्वस्य मातरं ततो वर्षशतं पूर्णं व्यधिक्रान्तं प्रपश्यतः सुधामये शिवे द्वीपे विकारं विदितं तदा सख्य इव तदा तत्र मेनिरे स्मानवस्थितान् देव्य प्रमुदिताकार नानाभरणमण्डिताः वयं प्यत्तिरमत्याद् बभूमिव विमोहिताः प्रनष्टमनसः सर्वे पश्यन् भावान् मनोरमान् एकदाता महादेवीं देवीं श्रीभुवनेश्वरीं तुष्टाव भगवान् विष्णुः युवती भावसंस्थितः श्रीभगवानुवाच नमो देवै प्रकृत्यैश्च विधात्यैत्र सततं नमः कल्याणै कामदायै च वृद्धिसिद्ध्यै नमो नमः सच्चिदानन्दरूपिण्यै संसारारणये नमः पञ्चकृत्यविधात्यैत्र ते भुवनेश्यै नमो नमः सर्वाधिष्ठानरूपायै कूटस्थायै नमो नमः अर्धमात्रार्थभूतायै हृल्लेखायै नमो नमः ज्ञातं मयाखिलमिदं त्वयि सन्निविष्टं त्वत्तास्य सम्भवलाय विदातरस्य शक्तिश्चत्तेद्यकरणे विदधप्रभाव ज्ञादाधुना सकललोकमयीति नूनं विस्तार्य सर्वमखिलं सतसद्विकारं सन्दर्शयस्य विकलं पुरुषाय काले तत्त्वैश्च षोडशभिरेव च सप्तभिश्च भासीन्द्रजालमिव न किल रञ्जनाय न त्वामृते किमपि वक्तु गदं विभाति व्यापैव सर्वमखिलं
सर्वमखिलं त्वमवस्थितासि शक्तिं विना व्यवहृतौ पुरुषोऽप्यशक्तो बम्बन्यदेन जननि बुद्धिमदा जनेन प्रीणासि विश्वमखिलं सततं प्रभावै स्वैस्तैजसा सकलं प्रकटीकरोषि अस्त्येव देवी तरसा किल कल्पकाले को वेददेवी चरितं तव वैभसवस्य त्रादा वयं जननि ते मधुकैडबाभ्यां लोकाश्च ते तु विदधा खलु दर्शिता वै नीता सुगस्य भवने परमां च कोडिं यद्दर्शनं तव भवानि महाप्रभावं नाकं भवो न च विरिञ्जि विवेदमादक कोऽन्यो किवेति चरितं तव दुर्विभाव्यं कानीकसन्धिभुवनानि महाप्रभावे ह्यस्मिन् भवानि रचिते रचनाकलापे अस्माभिरत्र भुवने हरिरन्य एव दृष्टः शिवः कमलजप्रतिदप्रभावक अन्येषु देवी भुवनेषु न सन्धि किन्दे किं विद्मदेवी विततं तव सुप्रभावं यच्चेन्भक्तेङ्क्रीकमलं प्रणिपत्य कामं चित्ते सदा वस्तुरूपमिदं तव तद् नामानि वक्त्रकुकरे सततं तवैव सन्दर्शनं तव पदाम्बुजयो तदैव भूत्या यदस्मि सततं मयि भावनीयं त्वां स्वामिनीति मनसा ननुचिन्तयामि एषा वयोरविरदा किल वे विभूय आप्ति तदैव जननी सुदयोरिवार्ते त्वं वयसि सर्वमखिलं भुवनप्रपञ्चं सर्वज्ञा परिसमाप्तिनिदान्तभूमि किं पामरेण जगदम्ब निवेदनीयं यद्युक्तमाचर भवानि तवेङ्गितं स्यात् ब्रह्मा सुधृत्यपदि विष्णुमुरुमापदिश्च संकारकारकयं तु जने प्रसिद्धिः किं सत्यमेतदभिदेवि तवेचया वै कर्तुं क्षमा वयमजे तव शक्तियुक्ताः दात्री धराधरसुतेन जगद्बिभर्ति आधारशक्तिरखिलं तव वै बिभर्ति सूर्योऽभिबाधि वरदे प्रभयायुधस्ते त्वं सर्वमेदमखिलं विरजा विभासि ब्रह्माकमीश्वर वरः किल ते प्रभावात् सर्वे वयं जनियुधा न युधा तु नित्याः केनेसुराशतमगः प्रमुखाश्च नित्या त्वमेव जननी प्रकृतिपुराणा त्वं चेत् भवानि दयसे पुरुषं पुराणं जानेकमद्य तव सन्निधिगत् सदैव नो चेदकं विभुरानादिरहीनीह ईशो विश्वात्मधीरिदिदमप्रकृतिः सदैव विद्या त्वमेव ननु बुद्धिमदां नराणां शक्तिस्त्वमेव किल शक्तिमदां सदैव त्वं कीर्तिकान्तिकमलामलदुष्टिरूपा मुक्तिप्रदा विरधिरेव मनुष्यलोके गायत्रसी प्रमदवेदकला त्वमेव स्वाहा स्वदा भवति सगुणार्थमात्रा आन्मायमेव विहितो निगमो भवत्यै सञ्जीवनाय सततं सुरपूर्वाजानां मोक्षार्थमेव दजयस्य किलं प्रपञ्चं तेषां गदा खलु यतो ननु जीवभा भावम् अंश अनादिनिधनस्य किलानघस्य पूर्णार्णवस्य वितता हि कदा तरङ्गाः जीवो यदातु परिवेति तवैव कृत्यं त्वं संसाहारस्य किल मेददिति प्रसिद्धं नाड्यं नडेन रचितं विददेन्दरङ्गे कार्ये कृते विरमसे प्रदिदप्रभावा त्रादा त्वमेव मम मोहमयाद्भवाद्दे त्वाम्बाम्बिके तदतमेदि महार्दिते च रागादिभिर्विरचिते विददे किलान्दे मावेव पाहि बहुदुःखकरे च काले नमो देवि महाविद्ये नामामि चरणौ तव सदा ज्ञानप्रकाशं मे देहि सर्वार्थदे शिवे इति श्रीदेवी भगवते तृतीयस्कन्धे चतुर्थोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द थैंक यू।